ओम यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि कुर्मान्यासन् इहनाकं महिमानस्सृजन्ति इत्रे पूर्वे साध्यासन्ति देवाः बिरुगुंदा देवी स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः मूर्धन्धिकाद्भेजं शन्नो अस्तुभ्यपदे शं चतुष्पदे ओम शान्ति शान्ति शान्तिः ओम सहस्रशीर्षा पुरुषः सहस्राक्षसपाद स भूमिं विश्वतो वृत्वा अत्यतिष्ठदशाङ्गुलं पुरुषये वेदकं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वशेषासनः यद्धन्ते नातिरोहति एतावानस्य महिमा अतो जायतुश्च पुरुषः पादोश्च विश्वभूतानि त्रिपादास्य मृदन्तभिः त्रिपादोर्ध्वा उदये पुरुषः पादोस्य पूर्वो तदस्य द्वैष्यः पद्भागं शूद्रो अधायत मुखादिन्द्रग्रश्च प्राणद्वायुरधायत नाभ्यासिदन्तरिक्षं शीर्षोद्धोश्चमवर्धत पञ्चाङ्गोमितिशस्त्रन्यधास्ते धाता पुरश्चाच्छपदजहारा चक्रमृष्टान्तशस्त्रशस्त्रः तमेवं विज्ञानमुग्रहे भवति नान्यभर्गा विद्यते यनाय ओम देहनाकं महिमानस्सृजन्ते यत्रे पूर्वे साध्यासन्ति देवाः अद्य सम्बोधः प्रतिवैरसाच्च विश्वकर्मण समवर्ततादि तस्वद्भ्रष्टाविधदरूपमेति तत्पुरुषण्य विश्वमाशन्नग्रे आदित्यवर्णं तपसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यथास्ते धाता पुरस्ति तस्मात् विराडा जायत विराजो आदिपुरुषः सजातो अच्चरिच्यत पश्चान्मानाः अवश्यं पुरुषं वशं तैयज्ञं बर्हिषि पुरुषं पुरुषं जातमक्रतः तेन देवाय जन्त साध्याभिषेकस्यै तस्मात् यज्ञ सर्वभूतः ऋतस्सामान्यजिग्नरे तस्मात् अश्वाधारेत ये केजो भयागतः गावोः जिग्मरे तस्मात् जाताझवयः जाताझवयः यत् पुरुषं यदधु कथितापि कल्पयन् मुखं किमस्य गोबाहु का ऊरुपाधा उच्यते राम नाम परन्नमे श्री राम राम रामेति मनोरामे मनोरमे ओम श्री राम राम रामेति मनोरामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम परन्नमे श्री राम राम रामेति मनोरामे मनोरमे ఇవి సరిపోతాయి सहस्रनाम तत्तुल्यं ఇవన్నయ్యనా ఇవన్నయ్యాలా ఏంటి వీళ్ళన్నీ जय राम जय जय राम ओम श्री राम जय राम जय जय राम ओम श्री राम जय जय राम ओम जय हनुमान जय जय हनुमान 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 अभिषेकाనికి సంబంధించిన అభిషేకానికి ओम श्री राम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने राम नाम वरानने ओम श्री राम राम रामेति रमे रामे मनोरमे राम वरानने राम ओम यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि कुर्मान्यासन् इहनाकं महिमानस्सृजन्ति इत्रे पूर्वे साध्यासन्ति देवाः बिरुगुंदा అక్కడ चन्द्राभिरन्मयं लक्ष्मीं जातवेदो ममावह राममावह जातवेदो लक्ष्मीमनवगामिनी आदित्यवर्णे तपसोऽधिजातो वनस्पतुस्तव वृक्षोधबिल्वः तस्य फलानि तपसानुजन्तु मायान्तर
క్లాత్ బయట ఇక్కడ కొట్టి బియ్యం ఎందుకు కొట్టి సాయి పై పప్పట్లా వెంకటరమణ